Om Asmatgurubhyo Namaha. Welcome to day 2 of the Sankshepa Ramayana series. Along with Sankshepa Ramayana, let us pay our respects to sage Valmiki who has written this Mahakavyam, Hanuman as our Acharya, celebrate the greatness of Sri Ramayanam, and of course, let's pay our respects to Sri Rama himself. Today, I will be starting off with 2 Prarthana shlokas on sage Valmiki, followed by shlokas praising Sri Rama from the Sankshepa Ramayana. कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलं वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानाथं को न याति परां गतिम्। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजित्रुररिन्दमः आजानुबाहुः सुशिरा सुललाटः सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णप्रतापवान् पीनवक्षो विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वस्य समाधिमान् प्रजापतिसमः श्रीमान् दातारि पुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः।